इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् विज्ञान प्रौद्योगिकी नवाचार क्षेत्रेष् भारतस्य उत्कृष्टतम कार्यप्रणाली अस्ति। भारतीय प्रौद्योगिक संस्थानानि वैश्विक समस्यानां समाधानार्थं वर्तन्ते सर्वथा सक्षमाणि। प्रधानमन्त्री श्रीनरेन्द्रमोदी दृश्य श्रव्य संवाद प्रणालिकया अद्य अलीगढ़ मुस्लिम विश्वविद्यालयस्य शताब्दि समारोहं समबोधयत्। प्रधानमन्त्रिणा देशवासिनः अध्यर्थिताः यत् आत्मनिर्भर भारत माध्यमेन नवं राष्ट्रं विनिर्मातुं सम्भूय कार्यम् आचरन्तु। ब्रिटेनदेशे कोरोना महामार्याः नवं रूपमेकं समक्षमायातम्। केन्द्रप्रशासनेन अभिनवाः अनुपालनीयाः दिशानिर्देशाः प्रख्यापिताः सन्ति। कोरोनातः स्वस्थता प्रतिशतता आहत्य 95.5 परिमिता सञ्जाता। कोविड-19 महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यति। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी प्रावोचत् यत् विज्ञान प्रौद्योगिकी नवाचार क्षेत्रेष् भारतस्य उत्कृष्टतम कार्यप्रणाली अस्ति। अपि च भारतीय प्रौद्योगिक संस्थानानि वैश्विक समस्यानां समाधानार्थं वर्तन्ते सर्वथा सक्षमाणि। प्रधानमन्त्री सद्य एव अन्ताराष्ट्रिय विज्ञान महोत्सवं समबोधयत्। दृश्य श्रव्य प्रणाल्या महोत्सवोऽयं सम्बोधयन् श्रीमोदी सबलं न्यगादीत् यत् अत्र क्षेत्रे भूयोऽपि सुष्ठु अनुसन्धान कार्याणां सम्पादनार्थं अथ कीदृगपि समस्यानां समाह्वानं समाधातुं संस्थानानां साहाय्यार्थं प्रशासनं सर्वसम्भवं समाचरति। प्रधानमन्त्री नरेन्द्रमोदी प्रत्यपादयत् यत् देशः तं मार्गं प्रति अग्रेसरति यत्र प्रत्येकमपि नागरिकः विना भेदभावं विकासकार्यैः लाभान्वितः स्यात्। श्रीमोदी दृश्य श्रव्य संवाद प्रणालिकया अद्य अलीगढ़ मुस्लिम विश्वविद्यालयस्य शताब्दि समारोहं सम्बोधयति स्म। अत्रावसरे प्रधानमन्त्रिणा देशवासिनः अध्यर्थिताः यत् आत्मनिर्भर भारत माध्यमेन नवं राष्ट्रं विनिर्मातुं सम्भूय कार्यम् आचरन्तु। अमुना सबलं निगदितं यत् सबका साथ सबका विकास सबका विश्वास इत्येतं मन्त्रं समाश्रयत् प्रशासनं प्रगतिपथि वर्तते आरूढम्। श्रीमोदी अब्रवीत् यत् अलीगढ़ मुस्लिम विश्वविद्यालय परिसरोऽयं लघु भारत समानम् अस्ति। अस्य विश्वविद्यालयस्य विविधता न हि केवलं आत्मनः प्रत्युत सकल राष्ट्रस्य वर्तते शक्तिः। युगपदेव श्रीमता मोदिना मुस्लिम बालिकानां संवर्धमाना शिक्षास्थितिरपि विवर्णिता। अस्य विश्वविद्यालयस्य शिक्षायाः इतिहासः प्रधानमन्त्रिणा भारतस्य अमूल्य न्यासत्वेन प्रतिपादितः। प्रोक्तं च विश्वविद्यालयेन एतेन विभिन्नैः देशैः समं भारतस्य स्थितिं सुदृढयितुं विहितानि कर्माणि। कोरोनापत्काले अलीगढ़ मुस्लिम विश्वविद्यालयेन नैकविधं प्रयासपुरस्सरं समाजस्य सेवा कृता। भारतीया उदीयमाना शिक्षास्थितिरपि अमुना सविस्तरम् उपस्थापिता। सममेव देशस्य स्वतन्त्रता सेनानीनां जीवनचरितम् अवलम्ब्य अनुसन्धान कार्याणि सम्पादयितुमपि प्रधानमन्त्रिणा विद्यार्थिनः परामृष्टाः। अत्रान्तरे असौ एकं प्रैषपत्रमपि प्रकाशितवान्। शिक्षामन्त्री रमेश पोखरियाल निशंक वर्यः अपि अस्मिन् कार्यक्रमे अन्तर्जाल तन्त्रमाध्यमेन सहभागिताम् आवहत्।
सम्प्रति वार्ताः भवन्तः आकाशवाणीतः शृण्वन्ति। ब्रिटेनदेशे कोरोना महामार्याः नवं रूपमेकं समक्षमागतम्। इति निध्याय केन्द्रप्रशासनेन अभिनवाः अनुपालनीयाः दिशानिर्देशाः प्रख्यापिताः सन्ति। एतदनुसारि नवम्बर 25 दिनांकतः आरभ्य दिसम्बर 23 यावत् तत्र ब्रिटेनदेशेभ्यः भारतं प्रत्यावर्तिताः नागरिकाः स्वीयं यात्रा विवरणपत्रं प्रपूरयिष्यन्ति। राज्यप्रशासनानि च निर्दिष्टानि यत् उक्तसमयावधौ भारतं समागतानां ब्रिटेन यात्रिणां कोरोना परीक्षणं कारयन्तु। परीक्षणे कोरोना संक्रमिताः जनाः एकान्तावस्थायां प्रेषयिष्यन्ते। अथ च कोरोना मुक्ताः जनाः 14 दिवसं यावत् एकान्तवासं करिष्यन्ति। अत्रान्तरे सुरक्षायाः मानदण्डस्य परिपालनं च ते करिष्यन्ति। सर्वकारेण कथितं यत् विमानयात्रावधावपि समये समये अस्याः सूचनायाः घोषणामपि भविष्यति। भारतीय सेनां बैंक ऑफ बड़ौदा इति वित्तकोषं चान्तरा सन्धिपत्रमेकं हस्ताक्षरितम्। एतं सन्धिपत्रानुसारं सेवानिवृत्ताः भवन्तु कार्यरता वा सकलसैनिकानां वित्तीय कार्यजातं बैंक ऑफ बड़ौदा निभालयिष्यति। वित्तकोषोऽयं सैनिकेभ्यः सातिशयम् आकर्षकाणि वित्तीय साहाय्य पुटकानि अपि प्रदास्यति, यथा दुर्घटना सम्बद्धं जीवनाभिरक्षा पुटकं, पूर्णतया शारीरिक अक्षमता, वायुयान दुर्घटना, बालानां शिक्षा, विवाह सन्निभानां कार्याणां समस्याः विनैव सम्पादनार्थं अत्र समुचित व्यवस्था प्रकल्पिता अस्ति। वित्तकोषः एटीएम अर्थात् धनाहरण सौविध्यमपि प्रयच्छति, येन कस्मादपि बैंकात् शुल्कमुक्तं धनाहरणं विधातुं शक्ष्यन्ते सैनिकाः। केन्द्रशासिते जम्मूकश्मीरे 80,200 जनपद विकास परिषदः आसनेभ्यः मतगणना शान्तिसन्धारण पुरस्सरं प्रचलत् अस्ति। अत्रान्तरे जम्मूकश्मीरेति संभागद्वयेपि मतगणना केन्द्रेषु सुदृढाः सुरक्षाप्रबन्धाः प्रकल्पिताः सन्ति। जम्मूकश्मीरे जनपद विकास परिषदः 44,100 आसनेभ्यः मतदानानि सम्पन्नानि आसन्, यत्र भूरिसंख्यायां मतदातृभिः स्वीयं मतं प्रयुक्तम्। प्राप्तसूचनानुसारं भाजपादलं जम्मूसंभागे मतगणनायाम् अग्रत्वं भजते। तत्रैव कश्मीरोपत्यकायां गुपकार घटकदलं विजयं प्रति परिलक्ष्यते। परिणामोद्घोषणा रात्रौ विलम्बेन प्रख्यापयिष्यते इति अनुमीयते। प्रधानमन्त्री नरेन्द्रमोदी बृहस्पतिवासरे प्रातः शान्तिनिकेतने स्थितस्य विश्वभारती विश्वविद्यालयस्य शताब्दि समारोहं सम्बोधयिष्यति। ध्येयमस्ति यत् प्रधानमन्त्री उक्त विश्वविद्यालयस्य कुलाधिपतिः अपि अस्ति। असौ दृश्यश्रव्यतन्त्रमाध्यमेन कार्यक्रमम् उद्बोधयिष्यति। अत्र कार्यक्रमे पश्चिमबंगालस्य राज्यपालः, केन्द्रीयः शिक्षामन्त्री अपि सहभागितां करिष्यतः। ध्यानास्पदं वर्तते यत् विश्वभारती विश्वविद्यालयस्य स्थापना गतशताब्दस्य 21तमे वर्षे गुरुदेव रवीन्द्रनाथ टैगोरवर्येण विहिता आसीत्। कोरोना महामार्याः 56,90,000 नूतनानि प्रकरणानि समक्षमायातानि। स्वास्थ्यमन्त्रालयानुसारं विगते अहोरात्रे विषाणुदुष्प्रभाविताः 1,300 जनाः कालकवलिताः अभूवन्। देशे कोरोना संक्रमणग्रस्तानां कुलसंख्या इदानीं 92,000,200,000 विद्यते। स्वस्थतामानं देशे 95.65 परिमितम् अस्ति। इति वार्ताः।